स्वाहाय साधुदैवताय दत्तदैवताय ओम नमः महत्वे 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 दानाध्याय इन्द्रस्य विक्रमस्य समागम ब्रह्मणोऽग्निराजा स्वाहा चन्द्रमाग्राय साधिदैवताय दत्तदैवताय ओम स्वाहा चन्द्रमाग्राय साधिदैवताय दत्तदैवताय स्वाहा सनिष्ठमाग्राय साधिदैवताय दत्तदैवताय कंद कंद प्रभक्ति प्रसवश्वरी एवादेवतमसात्रेण सतेन च स्वाहा रामेश्वराय ओम नमः शिवाय स्वाहा खंडलेश्वराय ओम नमः शिवाय स्वाहा वरुणेश्वराय ओम नमः शिवाय स्वाहा किलाटेश्वराय ओम नमः शिवाय स्वाहा पारेश्वराय ओम नमः शिवाय स्वाहा विश्वेश्वराय।